अस्याम ईपीजी पाठशालायां भवतां स्वागतम्। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रा। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्योऽस्मि। इतः पूर्वम् अथर्ववेदस्य सूर्यसूक्तस्य विषये भवता सम्यक्तया सर्वं पठितम्। इदानीम् एतस्मिन् पाठे भवान् अथर्ववेदस्य दुःस्वप्ननाशन सूक्तोक्त मंत्राणां तत्रोपवर्णितानां विषयाणां च अध्ययनं करिष्यति। मुख्यतया वेदो द्विविधः मंत्र रूपो ब्राह्मण रूपश्च। मंत्र भाग एव संहिता शब्देन व्यवहृतः। ब्राह्मण रूपो वेद भागस्तु मंत्र संहिता समुदायस्य व्याख्या रूप एव। अयं ब्राह्मण भागो यज्ञ यागादि स्वरूप बोधकतया प्रथितः। ब्राह्मणोपि त्रिधा विभक्तो वर्तते। ब्राह्मणम् आरण्यकम् उपनिषदश्च। यज्ञ विधि प्रतिपादको ब्राह्मण भागः। अरण्य व्याख्याताः यज्ञस्याध्यात्मिकं रूपं विवेचयन्तो वेदभागाः। आरण्यकानि तथा च उपनिषदो ब्रह्मबोधिकाः मोक्ष साधनानि। अयमेव भागो वेदस्यान्तरूपतया वेदांत इति कथ्यते। अथर्ववेदः विशेषतः ऐहिकं फलं प्रयच्छति। जीवनं सुखमयं कर्तुं येषां साधनानाम् आवश्यकता भवति तेषां सिद्ध्यर्थमिह विविधानाम् अनुष्ठानानां निर्देशः कृतो वर्तते। ब्राह्मणः वेदो अथर्ववेदः भवति। राजपुरोहितः राजा शान्तेः तथा पौष्टिकानां कार्याणां सम्पादनम् अथर्ववेदेन करोति। उक्तं च अथर्ववेद परिशिष्टे। यस्य राज्ञः जनपदे अथर्ववेदस्य ज्ञाता निवसति तस्य राष्ट्रं निरुपद्रवो भूत्वा वृद्धिम् अभिगच्छति। अस्य वेदस्योपलब्धेष्वनेकाविधानेषु अथर्ववेद ब्रह्मवेद अंगिरो वेदादीनि नामानि मुख्यतया सन्ति। मुख्यतया वेदो द्विविधः मंत्र रूपो ब्राह्मण रूपश्च। मंत्र भाग एव संहिता शब्देन व्यवहृतः। ब्राह्मण रूपो वेद भागस्तु मंत्र संहिता समुदायस्य व्याख्या रूपो एव। अयं ब्राह्मण भागो यज्ञ यागादि स्वरूप बोधकतया प्रथितः। ब्राह्मणोपि त्रिधा विभक्तो वर्तते। ब्राह्मणम् आरण्यकम् उपनिषदश्च। यज्ञ विधि प्रतिपादको ब्राह्मण भागः। अरण्ये व्याख्यायिताः यज्ञस्याध्यात्मिकं रूपं विवेचयन्तो वेदभागा आरण्यकानि तथा च उपनिषदो ब्रह्मबोधिकाः मोक्ष साधनानि। अयमेव भागो वेदस्यान्त रूपतया वेदांत इति कथ्यते। अथर्ववेदः विशेषतः ऐहिकं फलं प्रेक्षति। जीवनं सुखमयं कर्तुं येषां साधनानाम् आवश्यकता भवति तेषां सिद्ध्यर्थमिह विविधानाम् अनुष्ठानानां निर्देशः कृतो वर्तते। भगवान् पतञ्जलिः महाभाष्ये अथर्ववेदस्य शौनक पैप्पलाद नामाख्ये द्वे शाखे समुपलभ्यते। श्रौत यज्ञ संपादनाय चत्वारः ऋतयो भवन्ति। अध्वर्युः होता उद्गाता ब्रह्मा च। श्रौत यज्ञे ब्रह्मा नामकः ऋत्विकः मुख्यो भवति। अस्य मुख्यं कार्यमनेक विधानाम् अवलोकनं तथा त्रुटेर्मार्जनं च भवति। ब्राह्मणः वेदो अथर्ववेदः भवति। राजपुरोहितः राज्ञः शान्तेः तथा पौष्टिकानां कार्याणां संपादन अथर्ववेदेन करोति। उक्तं चाथर्ववेद परिशिष्टे। यस्य राज्ञः जनपदे अथर्ववेदस्य ज्ञाता निवसति तस्य राष्ट्रं निरुपद्रवो
भूत्वा वृद्धिम् अभिगच्छति। अस्य वेदस्योपलब्धे स्व अनेकाविधानेषु अथर्ववेद, ब्रह्मवेद, अंगिरो वेदादीनि नामानि मुख्यतया सन्ति। थर्व धातुः कौटिल्यार्थकः तथा हिंसावाचको अस्ति। अतएव अथर्व शब्दस्यार्थो अस्ति यत् अकुटिलतया वृत्त्या च मनसः स्थैर्य प्राप्त कर्ता व्यक्तिः साधकः वा। त्रयी शब्दोऽपि वेदस्य पर्यायतया स्वीक्रियते। अत्र वेदाः वेदमन्त्रवाचकाः वर्तन्ते। संहिता मन्त्रास्त्रिप्रकारकाः भवन्ति। गद्यपराः, पद्यपराः, गानपराश्चेति। तेन तत्र त्रैविध्ये ऋग्यजुःसाम्नां ग्रहणं प्राधान्येन भवति। वेदाश्चतुर्धा विभज्यन्ते यथा ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्चेति। भगवान् कृष्णद्वैपायनो वेदव्यासः स्वशिष्येषु सुमन्तु नामकं शिष्यम् अथर्ववेदमध्यापितवान्। अथर्ववेदे वर्णितानां विषयाणां विभाजनं त्रिधा कर्तुं शक्यते। यथा आध्यात्मिकम्, आधिभौतिकम्, आधिदैविकं चेति। आध्यात्म प्रकरणे प्रधानतया ब्रह्म जीव विषयकं, परमात्म विषयकं वर्णनं चास्ति। आधिभूत प्रकरणे राज्य शासन संग्राम शत्रु वाहनादीनां च वर्णनमस्ति। आधिदैविक प्रकरणे विभिन्न देवतानां, विविध यज्ञानां, कालादीनां च विषये प्रयोग विधिं संकलितमस्ति। अथर्ववेदस्य शौनकीय शाखायां 20 काण्डानि, 37+100 सूक्तानि, 87,900+ मंत्राश्च सन्ति। अथर्ववेदस्य गोपथ ब्राह्मणानुसारेण अथर्वा ऋषिः 20 ऋषिभिः दृष्टानां मंत्राणां संहितारूपेण संकलनं कृत्वा प्रवचनं कृतवान्। अथर्ववेदस्य सूक्तानां व्यावहारिकोपदेशाः अर्थदृष्ट्या महत्वपूर्णा वर्तन्ते। येषां मन्त्रभावः व्यावहारिक्यां नीत्यां भवितुमर्हति। यथा यत् संयमो न वियमो वियमो यन्न संयमः इन्द्रजाः सोमजाः आथर्वणमसि व्याघ्रजम्भनं मा। अर्थात यह संयतो वर्तते सा नैव दंडनीयः तथा यह असंयतो वर्तते सा सर्वथैव दंडनीयो वर्तते। अस्या नीतेः पार्श्वे इंद्रनीतेः सोमनीतेः आथर्वणनीतेश्च संकेतो लभ्यते। मन्ये एताः राज्य शासना नीत्यां सुप्रसिद्धाः आसन्। अथर्ववेदे दौर्बल्य भावनायाः सर्वतः निषेधो वर्तते। काचित् स्त्री कश्चित् पुमान् वा दुर्व्यवहारिको भवेत् चेत् स सर्वथैव दण्डनीयः। यथा यदि स्त्री यदि वा पुमान् कृत्यां चकार पाप्मनें तां तस्मै नयामस्य स्वमिवा स्वाविधान्या। अथर्ववेदे युद्धादिषु महत्वपूर्ण स्थलेष्वपि शत्रूणां बुद्धिविचार परिवर्तनार्थं प्रयोगो विपुलतया लभ्यते। अथर्ववेदं घोरकृत्या विधिना युक्तत्वेन प्रत्यंगिरस योगेन युक्तत्वेन च द्विशरीरशिराः कथ्यते। प्रत्यंगिरस योगस्य तात्पर्यम् अभिचारस्य प्रतिविधानमर्थात् शांति पुष्टि कर्म में वर्तते। आंगिरसकल्पे मारण मोहन उच्चाटनादि प्रख्यात सत्कर्माणां विधानं वर्तते। एवं भगवतः वेदव्यासस्य नारदीय पुराणे वचनं वर्तते तत्र चांगिरसे कल्पे सत्कर्माणि सविस्तरम् अभिचार विधानेन निर्दिष्टानि स्वयंभुवा। वेदत्रयी यत्र पारलौकिक फलदाता वर्तते तत्राथर्ववेदः लौकिक फलदाता वर्तते। राज्ये अथर्ववेदस्य विशेष महत्वं वर्तते।
राज्ये शांतिक पौष्टिक कर्मणः दुःस्वप्न नाशन फल ज्ञानस्य च महती आवश्यकता भवति। एवं विधस्य सर्वेषां विधानम् अथर्ववेदे वर्तते। दुःस्वप्न नाशन सूक्तस्य परिचयः। एतत् सूक्तम् अथर्ववेदस्य शौनक शाखायाः एकोनविंश काण्डस्य सप्तमानुवाकस्य पंचसप्तमे अध्याये पठितं वर्तते। अस्य सूक्तस्य ऋषिः यमः, देवता दुःस्वप्नः। सूक्तस्य यः देवता भवति सा एव तस्य प्रयोगस्य तस्य सूक्तस्यानुष्ठानस्य फलं ददाति। देवता शब्दः देव धन तल धन टाप प्रत्ययेन देवता शब्दः निष्पद्यते। देवता शब्दस्य निर्वचनं देवो दानाद्वा दीपनाद्वा द्योतनाद्वा इति भवति। देवानां भद्रा सुमतिर्यजूयतां देवानागुं रातिरभिनो निवर्ततां मा देवानागुं सख्यमुपसेदि मा वयं देवान आयुः प्रतिरन्तु जीवसेम। अर्थात कल्याणकारिणी देवानां शोभना बुद्धिः अस्मान् प्रत्यभिमुखी भवतु। देवस्य दानं नो अभिनिवर्ततां वयं देवानां सख्यं मैत्रीं प्राप्नुयाम। देवाः अस्माकं सखीनामायुः प्रवर्धयन्तु। किमर्थं? जीवसे चिररात्राय जीवनाय अमृतत्वाय मोक्षलाभायेति यावत् मनुष्यो यस्मिन् दिवसे अस्याः प्रकृत्या उत्संगे नेत्रोन्मीलनम् अकरोत् तत्प्रभृति प्रधान रूपेण जीवात्मा प्रकृतिः तथोक्तयोर्द्वयोः प्रवर्तकश्चेति विषयान् अधिकृत्य विचारयितुम् आरभत। यद्यपि सर्वाणि दर्शनानि भगवत्सत्तां नाङ्गीकुर्वन्ति तथापि आस्तिकानि नास्तिकानि च दर्शनानि जीवेश्वर प्रकृतिरधिकृत्य विस्तृतं विचारं चक्रुः। भगवदस्तित्वं मनङ्गीकुर्वाणायपि भगवत्सत्ताम् अधिकृत्य बहून् हेतुवादांश्च चक्रुः। वेदस्यावलोकनेनेदं स्पष्टो भवति यत् ईश्वर एव सृष्टि स्थिति लय हेतुरिति यथा। अरे अस्य महतो भूतस्य निःश्वसितमेतत् यद् ऋग्वेदो यजुर्वेदः सामवेदो अथर्ववेदश्चेति यस्य निःश्वसितं वेदा यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थं महेश्वरम्। यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तं ह देवमात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। श्रीमद्भागवतेऽपि जन्माद्यस्य यतोऽन्वयादितरतश्चार्थे सविज्ञास्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। सृष्ट्वा पुराणि विविधान्यजयात्मशक्त्या वृक्षान् सरीसृपशून् खगदंशमत्स्यान् तैस्तैरतुष्टहृदयः पुरुषं विधाय ब्रह्मावलोकधिषणं मुदमापदेवः। धर्मा अधर्म योर्विषये वेदानां प्रामाण्यम् अक्षुण्यम्। धर्मा अधर्म व्यवस्थापि वेदाधीनैव। वेद विहित कर्मणाम् अनुष्ठानेनैव मनुष्यः श्रेयः प्रेयश्चोभे आयसेनाभिधिगच्छति। धर्म अधर्म व्यवस्थापि वेदाधीनैव। वेद विहित कर्माणाम् अनुष्ठानेनैव मनुष्यः श्रेयः प्रेयश्चोभे आप्यनायासेन अधिगच्छति। अस्य धर्मस्य अनुष्ठानेनैव मनुष्यो अभ्युदय निःश्रेयसो प्राप्नोति। स्वकृतस्य कर्मणो अनुरूपमेव जीवस् तत्तज्जन्मानि सुखं दुःखं स्वर्गं नरकं लभते। वेदा एव मनुष्यं विहित कर्मसु प्रवर्तयन्ति तथा निषिद्ध कर्मभ्यो निवर्तयन्ति च। तथा च
अत्र वर्णित दुःस्वप्न नाशन सूक्तस्य यः देवता अस्ति दुःस्वप्न नाशनः तस्य शरीरस्यापि वर्णनम् अत्र विद्यते। श्रुति कथयति यत् विराट पुरुषः शिरो मुख चक्षुः श्रोत्र मनो बाहुरु प्राणनाभि पद प्रभृतिभिः निखिलं विश्वमचरयत् निखिलं विश्वम् अरचयत्। अत्र नारायणस्य दुःस्वप्नस्य च शिरः प्रभृत्यङ्गानां मनुष्यवच्चर्चा विहिता वर्तते। पौरुषविधिकैः कर्मभिः एव संस्तूयन्ते देवताः तेषां मनुष्यवत् देवता विधानम् अर्थात् यथैव हि मनुष्याः प्रयोजनेषु नामाख्यातोपसर्ग निपातैर्यथार्थमभिव्यहरन्ति एवमेव देवापि अपि वा पुरुष विधानामेव सतां कर्मात्मान् एते स्युः। यथा यज्ञो यजमानस्य यथा कलां यथा सफम् इति सूक्तेन राजपुरोहितः दुःस्वप्नद्रष्टारं राजानम् अभिमन्त्रयते। एतस्मिन्नेवार्थे अस्य सूक्तस्य विनियोगः वर्तते। यथा चन्द्रस्य कला वर्तते ह्रासं च लभते यथा अवदानार्थं संस्कुर्वन्तः ऋत्विजः हतस्य पशोः अवदानीयान्यङ्गानि सहादाय अन्यत्र नयन्ति यथा प्रविद्धं ऋणं जनाः अपगमयन्ति एवं सर्वमनर्थजातं दुःस्वप्नफलमप्रिये शत्रोः नरे स्थापयामः। राजा कोऽपि अन्यो वा अस्य सूक्तस्य पाठात् दुःस्वप्नजं फलं न हि प्राप्नोतु सर्वस्य मङ्गलं भवेत् इति कामनया एतत् सूक्तं पठितं वर्तते। दुःस्वप्नः दृष्टः क्रूर इव वर्तते न कस्मादपि विभेति स्वभावेन दुःखदातायं यमलोकादिहागत्य भूलोकवासिनो जनान् स्त्री पुरुषान् मृत्युसूचक सदृशं दुःखं ददाति। रोगाणां विनाशकाः ये चिकित्सकाः सन्ति ते औषधादिभिर्निदानं कुर्वन्ति परन्तु दुःस्वप्नस्य स्वरूपं ज्ञात्वा न को प्रतिकारं कर्तुं समर्थः। दुष्कर्मकर्तारः पापिनः पुरुषाः दुःस्वप्नस्य भयङ्करमनिष्टकरं फलं लभन्ते। सुकर्माणः पुरुषाः अस्वप्नेन दुःखस्वप्नाभावेन पुण्यकर्म निमित्तं दीर्घजीवनं प्राप्नुवन्ति। दुःस्वप्नः सृष्टेः पूर्वं विधात्रा सह स्वर्गे मोदमानः निवसति स्म। सृष्टिरनन्तरं भूमौ आगत्य दुष्कर्म कर्तुः पुरुष सकाशात् मृत्युसूचनार्थं प्रादुर्भूतो अस्ति। वयं भगवन्तं विश्वनार्थं प्रार्थयामहे यत् दुःस्वप्नजं दुःखं अस्माकं समीपे मा आगच्छतु इति। दुःस्वप्न नाशन सूक्तस्य महत्वं दार्शनिक विचारधाराश्च। दुःस्वप्न सूक्त पाठेन दुःस्वप्न जनितानिष्टं दुष्प्रभावो वा विनश्यति। मृत्युसूचक दुःस्वप्नात् सुरक्षा तथा आयुवृद्धिरपि जायते। यमपाश भयभीताः जनाः सुकर्मरता भवन्ति। दुःस्वप्नः स्वयं असुरः पक्षीयः सन् तेभ्यः सकाशात् देवानां समीपम् आगत्य सुकर्माणः साधु पुरुषाः पुण्यप्रभावेन पुण्यकर्मजनित पूर्णायुः प्राप्नुवन्ति इति। दुःस्वप्नस्य उत्पत्तिकारणं ज्ञात्वा जनाः तस्य पाशं विमोचयितुं सुकर्मकराः भवन्ति। सत्कर्म कर्माणं जनं त्यक्त्वा दुःस्वप्नः स्वपरिजनैः सह दूरदेशं गच्छति। यथा ऋत्विजः तस्य पशोः अवदानानि अङ्गानि सहादाय अन्यत्र गच्छति
यथा राजानः परराष्ट्रं विनाशयितुं संहता भवन्ति ऋणभारं जना यथा शीघ्रं त्यजन्ति तद्वत् दुःस्वप्न जनित निखिलं फलं सूक्त पाठेन अन्यत्र शत्रुगृहं गच्छति। यमहस्तस्वरूप दुःस्वप्नस्य भद्रकारी यः कश्चित् अंशः वर्तते तत्सूक्तयापिनं समागच्छतु। अश्वो यथा अश्वः स्वशरीर संलग्नं रजोधूसरं धुनोति तद्वत् सूक्त पाठिनं दुःस्वप्न जनित सर्वान् अनिष्टान् स्वप्न दर्शकारिणः सकाशात् दूरी भवन्ति। दुःस्वप्न प्रभावान् अनिष्ट कर फलम विनश्यति। आर्थिक शारीरिक सामाजिक लाभाय च सूक्त में तत पठितव्यम। दुःस्वप्न नाशन सूक्तोक्त मंत्राणाम पाठः यथा कलाम यथा सफम इति प्रथम मंत्रस्य संहिता पाठः द्रष्टव्यः पठितव्यश्च। हरि ओम मा यथा कलाम यथा सफम यथर्णं सन्नयन्तीं एवा दुःस्वप्न्यं सर्वमप्रिये संनयामसि। अस्य पदपाठः यथा कलां यथा सफं यथा ऋणं सम अनयन्ति एव दुःस्वप्न्यं सर्वं अप्रिये सम नयामसि। यथा यादृशं कलां चंद्रस्य कला दिने दिने वर्धते अपक्षीयते च यथा यादृशं अश्वाः पदात् पदं स्थापयन्ति मार्गस्य पारं गच्छन्ति तथा श्रौत यज्ञे अवदानाय व्यापादितस्य पशोः भागं संस्कृत्य ऋत्विजो अन्यत्र गमयन्ति। यथा सामान्याः जनाः ऋणस्य भारम् अपयन्ति तद्वत् दुःस्वप्न जनित दुःखं शत्रोरुपरि क्षिपन्ति। यदि राजा रात्रौ दुःस्वप्नं पश्यति तस्य दुःखेन दुःखिताः सन् राजपुरोहिताः राज्ञः दशां दृष्ट्वा शान्तिपाठं विधाय च सर्वं दुःस्वप्न जनिताम् अमंगल फलं तस्य शत्रुनृपोपरि क्षिपन्ति। एतत् सूक्तम् अथर्ववेदे दुःस्वप्न जनित अमंगल नाशनाय पठितं वर्तते। सम्राजानो अगु इति द्वितीय मंत्रस्य संहिता पाठः। हरि ओम सम्राजानो अगुः समृणान्यगुः संकुष्ठा अगुः संकला अगुः समस्मासु यद्दुःस्वप्न्यं निर्द्विशते दुःस्वप्न्यं सुवामा। पदपाठः सम्मा राजानः अगुः सम्मा ऋणानि अगुः सम्मा कुष्ठाः अगुः समा कलाः अगुः सम्मस्मासु यत् दुःस्वप्न्यं निद्विशते दुःस्वप्न्यं मा सुवाम। यथा यादृशं राजानः नृपाः शत्रुराष्ट्रं विनाशयितुं सन्नद्धाः भवन्ति यथा जनाः ऋणानि एकत्र भूतानि ऋणरूप धनानि अगुः यथा शीघ्रं ददति त्यजन्ति वा यथा यादृशं कुष्ठरोगं स्वित्रं वा अगुः औषधिभिः दूरीकुर्वन्ति त्यजन्ति वा। यथा चन्द्रस्य कला प्रकाशं वर्धते अपक्षीयते वा एवं रात्रिजनित मंगल परम दुःस्वप्न फलं मंत्र पाठैः शत्रुपरि क्षिपन्ति। एतदर्थमेषः मंत्र पठितः। देवानां पत्नीनाम् इति तृतीय मंत्रस्य संहिता पाठः।
हरि ओम मा देवानां पत्नीनां गर्भो यमस्य करयो भद्रा स्वप्न स मम यः पापस्तद्दिशते प्रहीणमः मातृष्टानामसि कृष्णशकुन्नेर्मुखं मा पदपाठः देवानां मा पत्नीनां गर्भयमस्य करो यः भद्रः स्वप्न सः मम यः पापः ततो द्विषते प्राहिणमः मातृष्टानाम् असि कृष्ण असुकुने मुखम। हे स्वप्न रूप देव विशेष देवानां देदीप्यमानानां गंधर्वाप्सरसां पुत्रः सुत सदृशैव यमस्य धर्मराजस्य करः हस्त इव दुःस्वप्न रूप देव विशेष यत तव शुभ फल मस्माकं पार्श्वे आगच्छतु तथा तव पापः अनिष्टजनकं फलं तत्सर्वं दिशते अस्माकं शत्रुजनानां पार्श्वे गच्छतु सर्वदुःस्वप्न जनित अनिष्टकरं फलं शत्रुनृपोपरि गच्छतु इत्यर्थः। तं त्वा स्वप्न तथा इति चतुर्थ मंत्रस्य संहिता पाठः। हरि ओम मा तं त्वा स्वप्न तथा संविद्मासा त्वं स्वप्नास्वैव कायमस्वैव नीनाहं माम् अनास्माकं देवपीयुं पियारुं वप यदस्मासु दुःस्वप्नं यद्गोसु यच्चनो गृहे पदपाठः। तं त्वा स्वप्न तथा सं विद्म सः त्वं स्वप्न अस्वहायैव कायं मा अस्वहायैव नीनाहम् अनास्माकं देव अपीयुं पियारुं वप यत अस्मासु दुःस्वप्न्यं यत् गोसु वत् च नः गृहे। हे स्वप्न तम तादृशं त्वा त्वां तथा तथाविधं समसुष्ट रूपेण विद्मः जानीमः। सः पूर्वोक्त गुणयुक्तत्वं स्वप्नः दुःस्वप्न अस्वहावादी इव यथा नीनाहं शरीर संलग्न धूलिम अवाकिरति दूरीकरोति त्यजतीति देवपीयुं देवानां वाधकं यज्ञ विनाशकर्तारं अवतिरस्कुरु अस्माकं पुरुषाणां सर्व मनर्थ जात अस्मत्तः पृथक् कुरु। गोसु धनेषु तथा गृहेषु यत् अनर्थपरकं दुःखं वर्तते तत्सर्वं निष्कासय अनास्माकस्तत् इति पंचम मंत्रस्य पाठः। अनास्माकस्तद् देवपीयुः पियारुर्निष्कमिव प्रतिमुञ्चतां माम् नवारत्नीनपमया अस्माकं ततः परीं दुःस्वप्न्यं सर्वं दिशते निर्दयामसीम्। अस्य पदपाठः। अनस्माकः ततो देव अपीयुः पियासः निष्कम् ऐव प्रतिमुञ्चतां मा नव अरत्नीम् अप अमयाः अस्माकं ततः परि दुःस्वप्न्यं सर्वं द्विषते निहिदयामसि। हे दुःस्वप्न रूप देव विशेष अनास्माकः अस्मत्तभिन्नं देवपीयुः देवशत्रुः यज्ञ विनाश कर्तारः पीयारुः अस्माकं
वधकर्ता यज्ञ विनाशकर्तारं निष्क्रम स्वर्णाभरणम् इव यथा प्रतिमुञ्चतां स्वशरीरे धारयतु। दुःस्वप्न फलं तस्यास्तित्वं विनाशाय अस्माकं वपुषि शरीरे यद् दुःस्वप्न जनित फलं विद्यते तथा गृहेषु भवनेषु यत् अनर्थकरं फलमस्ति तथा यत् गवां गणेषु यत् अनर्थ फलमस्ति अस्मान् निवारय। नवारत्नि प्रमाणम् अपो अमयाः अपसारय ततः तदनन्तरं सर्वं दुःस्वप्न फलम् अप्रिये शत्रुजने सन्नयामसि प्रेरयामः। अथर्ववेदास्य दुःस्वप्ननाशनं नाम्नि सूक्ते राजपुरोहितः दुःस्वप्नद्रष्टारं राजानम् अभिमन्त्रयते। एतत् सूक्तम् अथर्ववेदस्य शौनकशाखायाः 19काण्डस्य 7मानुवाकस्य 75तमे अध्याये पठितं वर्तते। अस्य सूक्तस्य ऋषिः यमः देवता दुःस्वप्नश्च उक्तं परिशिष्टे कुञ्जरं वा प्रमत्तम् अश्वम् एवेतं गोवृषं वा यानं युक्तं वाजिभिर्यथारोहयेत स्वप्नकाले मुख्य विद्यान् मानसो यामभीष्टां तस्मात् तां रात्रिं प्रयतः स्वपेत। उक्तं परिशिष्टे कुञ्जरं वा प्रमत्तम् अश्वम् एवेतं गोवृषं वा यानं युक्तं वाजिभिर्यथारोहयेत स्वप्नकाले मुख्य विद्यान् मानसो यामभीष्टां तस्मात् तां रात्रिं प्रयतः स्वपेतु। स्वप्नं दृष्ट्वा ऋग्भ्यो निवेदयेत परोपेहि यो न जीवोऽसि विद्मते स्वप्न जनित्रं यथा कलां यथा सफम् इति राजानम् अभिमन्त्र्य यथागतं गच्छेतु इति तत्र प्रथमा यथा कलां यथा सफम् इति सूक्तेन पुरोहितो दुःस्वप्नदर्शिनं राजानम् अभिमन्त्रयते। दुःस्वप्ननाशनं नाम्नि सूक्तेऽस्मिन् 5 ऋचाः सन्ति। अस्मिन् पाठे अथर्ववेदस्य दुःस्वप्ननाशन सूक्तस्य आध्यात्मिकं सामाजिकं राजनैतिकं च वर्णनमस्ति तथा तत्रोपवर्णितानाम् ऐहिक आमुष्मिक लौकिक पारलौकिक फलपदात्रीणां विषयाणां च विमर्शो अत्रोल्लिखितः। यथा भगवती श्रुति कथयति तं त्वा स्वप्न तथा सं विद्म सत्वं स्वप्नास्वैव कायमस्वैव नीनाहं मा अनास्माकं देवपीयुं पियारुं वपो यदस्मासु दुःस्वप्नं यद गोसु यच्चनो गृहे। वेदत्रयी यत्र पारलौकिक फलदाता वर्तते तत्राथर्व वेदः लौकिक फलदाता वर्तते। राज्ञे अथर्ववेदस्य विशेष महत्वं वर्तते। राज्ञे शांति पौष्टिक कर्मणः दुःस्वप्ननाशन फल ज्ञानस्य च महती आवश्यकता भवति। धन्यवादः।